नियतिकृतनियमरहिताम्लादैकमयीमनन्यपरतन्त्रां न्यपरतन्त्रां नवरसरुचिरां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। कवेर्जयति। अस्तु, एतावता काव्यप्रकाशस्य मङ्गलपद्ये आकूतविशेषः यः अस्ति, आचार्यमम्मटस्य अभिप्रायविशेषः यः अस्ति, स अस्माभिर्ज्ञातः। मङ्गलं ज्ञात्वा काव्यस्य प्रयोजनं किम्? यतोहि प्रयोजनज्ञानं काव्यपठने, काव्यपरिचायकस्य ग्रन्थस्य पठने वा सहायं भवति अनुबन्धतया इति कृत्वा काव्यस्य किं प्रयोजनं? तो तत्र अविधेयभूतस्य काव्यप्रकाशस्य अविधेयं किमस्ति? काव्यं। तस्य तादृशस्य काव्यस्य प्रयोजनम् अभिधातुं सर्वादौ उपक्रमते ग्रन्थकारः, तदिदानीं वयं पश्यामः। एतावता इतः पाठः भवति। तत्र कारिका अस्ति, इत्थं काव्यं यशसेऽर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासम्मिततयोपदेशयुजे। भवन्तः अनुपठन्तु। काव्यं यशसेऽर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृत्तये कान्तासम्मितयोपदेशयुजे। सद्यः परनिर्वृतये, निवृत्तये इति कस्यचित् श्रुतिः आसीत् भवत्सु छात्रस्य, तथा नास्ति। निवृत्तिशब्दः नास्ति, निर्वृत्तिशब्दः अस्ति। अस्तु, तो सद्यः परनिर्वृतये। अस्तु, इदानीं पद्यस्य अर्थं कथं कुर्मः वयं? तत्र आदौ क्रियापदं पश्यामः। तेन क्रियापदेन तस्य पद्यभूतस्य संस्कृतवाक्यस्य अर्थं वयं कुर्मः। तर्हि इदमत्र पश्यामः, क्रियापदं किमिति। तर्हि क्रियापदं किमस्ति अत्र? न किमपि। अस्तु, सर्वेषु संस्कृतवाक्येषु क्रियापदं भवत्येव अथवा भवत्वेव इति नियमो नास्ति। अस्तु, तो यत्र कस्मिंश्चित् संस्कृतवाक्ये किमपि क्रियापदं न भवति, तदा तत्र सत्ता क्रियारूपेण आगच्छति। अस्तु, सत्ता नाम प्रेजेन्स्। अस्तु, सत्तार्थकः धातुः तत्र क्रियापदतया अस्माभिः आगृह्यते। अस्तु, आक्षिप्यते। यथा रामः इत्येवं केनचित् उक्तं, तो रामः किम् अस्ति, भवति, विद्यते। एवं सत्तार्थकाः ये धातवः सन्ति, तेषां तत्र समावेशः क्रियारूपेण भवति। अस्तु, तत्र सत्ता एव क्रिया भवति। हाँ, यदि विशिष्ट क्रिया काचित् विवक्षिता अस्ति, तदा तस्याः क्रियायाः वाचकः धातुः तत्र प्रयोक्तव्य एव। यथा भवान् विवक्षति रामः रसं पिबति, तदा पिबति इति क्रियायाः क्रियापदस्य प्रयोगः कर्तव्य एव। तादृश क्रियापदस्य प्रयोगं विना पानक्रिया पानक्रियां बोद्धा अवगन्तुं न शक्नोति। अस्तु, अतः यदि काचित् विशिष्टा क्रिया वक्तुम् इष्टा भवति, तदा वयं क्रियापदस्य प्रयोगं कुर्मः। परन्तु यदि कापि क्रिया, सत्तायाः इतरा कापि क्रिया यदि अस्माकं विवक्षा विषया न भवति, तदा वयं क्रियापदस्य प्रयोगं न कुर्मः। यथा छात्राः, गुरुकुलस्य छात्राः, एतावदेव मया यदि उच्यते, तदा कः अर्थः? तो गुरुकुलस्य छात्राः सन्ति। यदि मया इदं
विवक्षितम् अस्ति यद् गुरुकुलस्य छात्राः अत्र काव्यप्रकाशं पठन्ति तदा मया पठधातोः प्रयोगः तेन सह तिप्रत्ययस्य प्रयोगश्च कर्तव्य एव अर्थात् तिङन्तपदस्य प्रयोगः कर्तव्य एव तद्विना तत्र पठनक्रियायाः ज्ञानं श्रोतॄणां न भवितुमर्हति यतोहि पठनक्रिया काचित् विशिष्टा क्रिया अस्ति इयं सामान्या क्रिया नास्ति अतः अयं कश्चन नियमः भवद्भिः अवगन्तुं योग्यः यत् संस्कृतवाक्ये यदा सत्ता एव मुख्या क्रिया भवति तदा क्रियापदस्य प्रयोगं विनापि वाक्यार्थो भवति सिद्धः अस्तु हाँ यदि काचित् सत्तां विहाय ऋते सत्तायाः काचित् विशिष्टा क्रिया यदि अस्माकं विवक्षा विषया अस्ति चेत् तर्हि तस्याः क्रियायाः वाचको धातुः तत्र अवश्यं प्रयोक्तव्यः अस्तु तर्हि अस्मिन् वाक्ये यदि किमपि क्रियापदं नास्ति चेत् अत्र अस्ति भवति इत्यादि क्रियापदयोः क्रियापदानां वा अध्याहारः कर्तव्यः अस्तु तर्हि इदानीं वयं भवति इति क्रियापदस्य अध्याहारम् अस्मिन् वाक्ये कुर्मः येन अस्माकं वाक्यार्थः उपपद्येत अस्तु तर्हि इदानीं पश्यन्तु वाक्यं काव्यं यशसेऽर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासम्मिततयोपदेशयुजे आहत्य सप्तपदानि अत्र सन्ति पश्यन्तु काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये पञ्च उत्तरार्धे च द्वे पदे स्तः सद्यः परनिर्वृतये इत्येकं पदं कान्तासम्मिततयोपदेशयुजे इति द्वितीयं पदम् आहत्य सप्तपदानि अस्मिन् वाक्ये सन्ति तत्र काव्यम् एकमेव पदं प्रथमायाम् अस्ति अन्यानि सर्वाण्यपि पदानि कस्यां विभक्तौ सन्ति कश्चित् वक्तुं शक्नोति वा भवत्सु का विभक्तिरस्ति चतुर्थी विभक्ति अस्ति सत्यं सर्वत्र वयं पश्यामः यशसे तर्हि यशस् प्रातिपदिकमस्ति यशः यशसि यशांसि इति रूपाणि चलन्ति चतुर्थ्याः एकवचने यशसे इति रूपं भवति तथैव अर्थकृते अर्थकृत् इति क्विबन्त पदमस्ति क्विप् प्रत्ययान्तं पदमस्ति यथा तदासीत् खलु ग्रन्थारम्भे विघ्नविघाताय समुचितेष्टदेवतां ग्रन्थकृत् परामृशति तथैव अर्थकृत् ग्रन्थकृत् इतिवद् अर्थकृत् इत्यपि पदस्य निष्पत्तिः अस्तु तु अर्थकृत् व्यवहारविद् इत्यपि क्विबन्तं पदं शिवेतरक्षतये इति तिन् प्रत्ययान्तं पदमस्ति क्षतिः अस्तु क्षतिः सद्यः परनिर्वृतिः इत्यपि तिन् प्रत्ययान्तं पदमस्ति पुनः अन्तिमं पदमस्ति तत् क्विबन्तं पदमस्ति क्विप् प्रत्ययान्तं पदमस्ति कान्तासम्मिततयोपदेशयुजे अस्तु तर्हि तिन् प्रत्ययान्ताः ये शब्दाः भवन्ति तेषां चतुर्थ्याः एकवचने एतदेव रूपं भवति तये इति श्रूयते तत्र तये अन्ते यथा मतये है न गतये अस्तु मतिशब्दस्य तु विकल्पेन तत्र संज्ञा भवति अतः मत्यै मतये उभयं श्रूयते परन्तु मतये गतये है न भक्तये मुक्तये तथैव अत्रापि पश्यन्तु शिवेतरक्षतये अस्तु तथैव तत्र पश्यन्तु सद्यः परनिर्वृतये एतत् पदद्वयं तिन् प्रत्ययान्तमस्ति अन्यत् यत् पदकदम्बमस्ति चतुर्थ्याः तत्र सर्वत्र क्विप् प्रत्ययः अस्ति एकं पदमस्ति यत् सामान्यमस्ति यशः इति
यशसे अस्तु। परंतु सर्वत्र चतुर्थी अस्ति, तो चतुर्थी विभक्ति संप्रदान कारकम अविधत्ते खलु, चतुर्थी संप्रदाने इति। तेन अत्र कः अर्थः तस्य, तस्याः विभक्तेः? पश्यन्तु, काव्यं किमर्थकं भवति? अस्तु, अत्र प्रयोजनं बोधयितुं चतुर्थी आगता अस्ति। किमर्थकं काव्यं भवति इति वाक्यमत्र भवति। तो किमर्थकम् इति प्रश्नस्य उत्तरं कया विभक्त्या आयाति? चतुर्थ्या आयाति, है ना। किमर्थकं भवन्तः अत्र पठन्ति? ज्ञानाय। अस्तु, ज्ञानाय वयमत्र पठामः। काव्यशास्त्रस्य ज्ञानाय, साहित्यशास्त्रस्य ज्ञानाय वयं काव्यप्रकाशं पठामः। तर्हि कश्चित् पृच्छति, भोः छात्राः किमर्थकं भवन्तः पठन्ति? तो ज्ञानाय। तथैव अत्र प्रश्नो भवति, किमर्थकं काव्यं भवति? अर्थात् काव्येन कस्य अर्थस्य लाभो भवति? तो तत्र प्रथममस्ति काव्यं यशसे भवति। हाँ, काव्येन यशो भवति। यदि कश्चित् काव्यम् अनुसेवते, तस्य काव्यम् अनुसेवमानस्य जनस्य यशो भवति। यश तो आप जानते ही हो, नाम होना, है ना। और नाम भी कैसा? अवगुणों से नहीं, जो दुर्जनों का होता है, दुर्जनों का भी नाम होता है, वैसा नाम नहीं। गुणों की प्रसिद्धि के कारण जो आपकी प्रसिद्धि होती है, आपके गुणों की महिमा से जो आपकी प्रसिद्धि होती है, अगर हम सरल भाषा में देखें तो उसको यश कहते हैं, ठीक है। तो काव्यम यशसे भवति, तो एकम प्रयोजनमस्ति काव्यस्य यशः। अस्तु, यदि भवान् काव्यं करोति अथवा काव्यं पठति, तदा भवतः यशो भविष्यति इति निश्चितमस्ति। अस्तु, द्वितीयं काव्यस्य प्रयोजनं किमस्ति? काव्येन किं भवति? तदा उच्यते काव्यम् अर्थकृते भवति, अर्थकरणाय भवति। अस्तु, करणं कृत्, है ना, अर्थस्य कृत्, अर्थकृत्। अस्तु, तस्यै अर्थकृते, भाव में कुछ प्रत्यय है यहां पर, ठीक है। तो करणम कृत, ठीक है। कोई भी जो क्रिया है उसको करना है, उसको कहेंगे कृत। वहां पर तो जो था कृत प्रत्यय, वो कर्तार्थ, कोई प्रत्यय कर्तार्थ में था, है ना। लेकिन यहाँ पर किस अर्थ में है? भावार्थ में। भावार्थ में जब कोई प्रत्यय होता है तो वह क्रिया को बताता है। तो यहाँ पर कृत माने करने की क्रिया, करने वाला नहीं, करने की जो क्रिया है वो क्रिया। तो करणम कृत, अर्थस्य कृत, अर्थकृत, तस्यै अर्थकृते, अर्थात काव्य से अर्थ का लाभ होता है। काव्य जो है वो अर्थ को करने वाला होता है, अर्थ क्रिया वाला होता है, काव्य से अर्थ का लाभ होता है। अस्तु, तर्हि काव्यम अर्थकृते भवति। पश्यन्तु, अत्र टीकायामपि लिखितमस्ति खलु, अतः मया इदमत्र सन्निहितमस्ति, यतोहि अत्र संस्कृतटीका अस्ति अस्य ग्रन्थस्य। ततः भवतां या अस्ति मतिः सा काचित् इतोपि स्पष्टा भविष्यति। अस्तु, काव्यप्रकाशविषये। अतः यदा कदापि भवन्तः पठितुं वाञ्छन्ति कमपि ग्रन्थं, तदा तस्य ग्रन्थस्य संस्कृतटीकया पठन्तु। अस्तु, हाँ, यदि अवगमनं न भवति तदा हिन्द्याम् अथवा स्वमातृभाषया सः ग्रन्थः पठनीयः। परन्तु यदि ऐदं प्राथम्येन भवान् कमपि ग्रन्थं पठति, तदा संस्कृतटीका एव आश्रयणीया तस्य ग्रन्थस्य। अस्तु, अत्र पश्यन्तु, अधः एतदस्ति खलु, अत्र कृत् वित् युज शब्दाः भावे कुर्वन्ताः, है ना। व्यवहार विधि में विद धातु है, उससे कोई प्रत्यय है, तो वहां पर भी व्युत्पत्ति कैसे करनी है आपको, विग्रह कैसे करना है? वेदनम वित,
वेत्तीति वित् नास्ति, वेदनं वित्, है ना। तथैव योजनं युक्, युनक्तीति युक् नास्ति, योजनं युक्। अस्तु, तो भावे कुर्वन्ताः। अब देखिए, तो काव्यम कस्मै अर्थाय भवति, सर्वादौ यशसे भवति, काव्यात् यशो भवति, द्वितीयं काव्यात् धनं भवति। कश्चित् ब्रूते, गुरुजी काव्यमहं पठामि, काव्यमहं लिखामि, परन्तु अनेन मया क्रियमाणेन काव्येन उदरपूर्तिस्तु न जायते, यतोहि उदरपूर्तिरपि प्रयोजनमस्ति। इदानीन्तनजनानां तु उदरपूर्तिरेव प्रयोजनं, परन्तु ये खलु महीयांसो जनाः, तेषाम् उदरपूर्तिरपि प्रयोजनं भवति। तो उदरपूर्तिरपि भवतां विद्यया जायेत, तदर्थम् अत्र मम्मटाचार्यः कथयति यत् काव्येन अर्थस्य प्राप्तिरपि भवति, धनलाभोऽपि भवति। अस्तु, इदानीन्तन कवयः भवद्भिः द्रष्टुं शक्यन्ते खलु, कियत् धनं स्वीकुर्वन्ति ते, है ना। एकस्यां रात्रौ यदा कवितां पठितुम् आगच्छन्ति, संस्कृतकवीनां तावान् आग्रहो न भवति, परन्तु तदितर गुजराती भाषायां पश्यन्तु, हिंदी भाषायां पश्यन्तु, कुमारविश्वासादयः अनेके तत्तन्नाम धन्याः कवयः सन्ति। ये खलु एकस्यां रात्रौ कवितां पठितुम् आगच्छन्ति, महद्धनं, लक्षाधिकं धनं स्वीकृत्य गच्छन्ति भोः। तर्हि कविता काव्यं धनं करोति, अर्थस्य कृते भवति। अस्तु, पुनः काव्यात् किं जायते, तदा उच्यते काव्यं व्यवहारविदे भवति। वेदनं वित्, विन्नाम ज्ञानम्। इदानीं विद् नाम ज्ञाता नास्ति, यतोहि कर्तरि प्रत्ययः नास्ति। अहं वारं वारम् एकं तत्त्वं वदामि, भवन्तः एतत् मनसि कुर्वन्तु। विद् धातु से जो क्वित् प्रत्यय हुआ है वह कर्तार्थ में नहीं है, वह भावार्थ में है। तो यहाँ पर भी व्यवहार का को जानने वाला ऐसा अर्थ नहीं करेंगे, व्यवहार का ज्ञान, है ना, ऐसा अर्थ करेंगे। व्यवहार का ज्ञाता नहीं, व्यवहार का ज्ञान किससे होता है, तो काव्येन व्यवहार विद् भवति, व्यवहारस्य वेदनं ज्ञानं भवति। तो काव्यं व्यवहार विदे भवति। काव्य जो होता है वह व्यवहार के ज्ञान के लिए होता है। इदानीं कोऽयं व्यवहारः यस्य ज्ञानम् अस्माकम् अपेक्षितमस्ति, तर्हि एतत् सर्वं वृत्तिशास्त्रे आचार्य मम्मटः स्पष्टं करिष्यति। अस्तु, कथं व्यवहार ज्ञानम् आवश्यकमस्ति अस्माकं प्राणिनां कृते, कथम् अर्थस्य प्राप्तिः, अर्थलाभो आवश्यकः, अथवा कथं यशः अस्माकं भवति इति सर्वं स्पष्टं करिष्यति अग्रे वृत्तिशास्त्रे। अस्तु, तो त्रीणि प्रयोजनानि एतावता सिद्धानि काव्यस्य: यशः, अर्थकरणं, व्यवहारस्य ज्ञानं। चतुर्थं प्रयोजनमस्ति शिवेतरक्षति, है ना। कस्यचित् अर्थोऽपि अस्ति, अर्थमपि अस्ति महत्, धनमस्ति महत्, समृद्धिरस्ति महती, व्यवहारस्य ज्ञानमपि अस्य अस्ति, यशः अपि अस्ति, परन्तु प्रतिदिनं किंचिदमंगलम् अस्य भवति अदृष्टेन। बहुत नाम भी है, अच्छा पैसा भी है, व्यवहार का ज्ञान भी है, उचितानुचित व्यवहार ज्ञानमपि अस्ति, हाँ, सर्वम अस्ति, परंतु जैसे बेचारा घर से निकलता है, कभी गाड़ी का एक्सीडेंट हो जाता है, हाँ, कभी घर से सीढ़ी से नीचे उतर रहा है तो पैर टूट गया सीढ़ी से फिसल करके, क्या करे बेचारा। कभी तो है, लेकिन सब अच्छा है, नाम भी है, खूब बढ़िया है, लेकिन आए न आए दिन कोई अमंगल होता रहता है इसके साथ, है ना। तो शिवम मंगलम, हाँ, भद्रम तदितरत अमंगलम, तस्य शिवेतरस्य क्षतिः काव्येन भवति। अगर आप काव्य करते हैं तो आपके अमंगलों का नाश होता है। तो काव्यम शिवेतर क्षतये भवति। शिवेतरम नाम अमंगलम, शिवम मंगलम, तदितरत, इतरत नाम अन्यम, तद भिन्नं किं भवति, मंगलात् भिन्नं किं भवति, अमंगलम भवति। अस्तु, तर्हि अमंगलस्य नाशाय काव्यं भवति।
यदि भवान् काव्यं करोति अथवा काव्यं पठति तेन उत्पत्स्यमानम् अमङ्गलं ते नश्यति, उत्पन्नं वा अमंगलम नश्यति। अस्तु उभय विधम, दोनों प्रकार के अमंगलों का नाश। ऐसा नहीं कि अब पढ़ रहे हो, आज काव्य लिख रहे हो तो आगे 10 साल वाला जो अमंगल है उसका नाश होगा। आज आप मरे जा रहे हो लेकिन उसमें कोई शांति नहीं मिलेगी। एवं नास्ति। इदानीं यद उत्पन्नमस्ति तस्य उत्पन्नस्यापि उत्पत्स्यमानं यदस्ति अमंगलम तस्यापि नाशः काव्येन भवति। अतः काव्यम् अमंगलानां नाशाय भवति इत्येकं प्रयोजनम्। आहत्य चत्वारि प्रयोजनानि एतावता काव्यस्य उक्तानि मम्मटाचार्येण। अस्तु पंचमं प्रयोजनमस्ति सद्यः परनिर्वृतये। परा चासौ निर्वृतिः परनिर्वृतिः। हाँ, परत्वं नाम अलौकिकत्वं, हाँ, लोकोत्तरत्वं कस्याः निर्वृतेः। निर्वृत्तिर्नाम आनंदः। इसको लिख लीजिए। निर्वृत्ति शब्द का अर्थ होता है आनंद, है ना। और इसका उच्चारण करते वक्त आप ध्यान रखिए, निवृत्ति नहीं है ये, निर्वृत्ति ऐसा शब्द है, ठीक है। तो निर्वृतये, निर्वृत्तिर्नाम आनंदः। कोऽयम् आनंदः यः परो भवति तत्र परत्वं किं रूपमस्ति, तत् निरुच्यताम् आनंदगतं परत्वं तत्र उच्यते। परत्वं नाम तस्य आनंदस्य लोकोत्तरत्वं। तो आपको जब हम साहित्य शब्द का अर्थ बता रहे थे तब बताया था ना, अलौकिकानंद जनक ज्ञान विषयार्थ प्रतिपादकत्वं, हाँ, विलक्षण वैलक्षण्यम शब्दार्थयोः, है ना। शब्दार्थ साहित्यस्य बताया था कि नहीं। वही अलौकिकत्व अर्थ है यहाँ पर शब्द का। तो अच्छा, एक तो ये परानिर्वृत्ति होती है काव्य पढ़ने से, है ना। और परानिर्वृत्ति भी कैसे होती है? अब परानिर्वृत्ति भी अनेक साधनों से हो सकती है। अनेक साधनों से माने जब आप ध्यान करेंगे और तब जाकर के जो समाधि लगती है उसमें भी परानिर्वृत्ति होती है, ठीक है। उसमें भी लोकोत्तरानंद का लाभ होता है योगी को। लेकिन क्या वह काव्य के समान हो जाती है क्या? नहीं, उसके लिए तो बहुत यत्न करना पड़ता है ना। तो स आनंदः समाधि साध्यः यह आनंदः अस्ति स तु यत्न साध्यः अस्ति। अतः तत्र कालाक्षेपो महान अस्ति। काल का आक्षेप होता है उसमें, है ना, बहुत समय चाहिए उसके लिए। लेकिन काव्य में ऐसा नहीं होता। यदा वयं काव्यम् आस्वादयति तस्मिन्नेव क्षणे, आस्वाद क्षणे एव काव्यं प्रमातारं प्रति अलौकिकम् आनंदं जनयति। प्रमातरि अलौकिकम् आनंदं जनयति। अतः काव्यम् अलौकिकानंदाय अपि भवति। अस्तु, काव्येन आस्वादयितुः सहृदयस्य अलौकिकानंदो जायते। अस्तु, एवं पंच प्रयोजनानि एतावता काव्यस्य सन्ति। अन्तिमं प्रयोजनमस्ति कान्ता संमिततया उपदेशयुजे। अस्तु, इत्यपि एकं पदमस्ति मया आदौ उक्तं खलु, काव्यम् इत्येकं पदं, तदतिरिक्तं प्रायः तत्र 6 पदानि सन्ति इति नास्ति, अत्र 7 पदानि सन्ति। आहत्य समग्रे पद्ये 8 पदानि सन्ति। अस्तु, अत्र सन्धिरस्ति इति कृत्वा अस्माकम् एकपदत्वभ्रमः अस्मिन् पदे जातः। परन्तु अत्र 2 पदे स्तः। कान्ता संमिततया इत्येकं पदं, यत् खलु तृतीयान्तमस्ति उपदेशयुजे इत्येकं पदम्। अस्तु, तो उपदेशयुजे, हाँ, उपदेश भी करता है। उपदेशस्य योगः, उपदेशस्य योजनम् उपदेशयुक्, तस्यै उपदेशयुजे काव्यं भवति। काव्य अगर आप पढ़ते हो तो आपको उपदेश मिलता है। अच्छा, ये बताइए, उपदेश जो होता है वो किस प्रकार का होता है? कर्तव्ये प्रवृत्ति रूपः
अकर्तव्यात् निवृत्तिरूपः उपदेशः भवति खलु। अयमेव उपदेशो वा? यन्निषिद्धं कर्म तस्मात् निवर्तयति। हाँ, उपदेश वाक्यम यत् खलु विधेयं कर्म तत्र प्रवर्तयति, विधेयतया उपदिष्टे कर्मणि प्रवर्तयति, निषिद्धतया उपदिष्टात् कर्मणः निवर्तयति। ठीक है, वेद आदि में जो विहित हैं ऐसे कर्मों में प्रवृत्त कराना, और उन्हीं शास्त्रों में जो निषिद्ध कर्म हैं, अस्तु लसुन भक्षण आदि, ऐसे निषिद्ध कर्मों से निवृत्त कराना, यही तो उपदेश होता है कि नहीं। इदमेव शास्त्रस्य विधेयं भवति खलु। शास्त्रं किं करोति? तो शास्ति, तो शासनं नाम इदमेव। विधेये कर्मणि प्रवृत्तिः, निषिद्धात् कर्मणः निवृत्तिः। अस्तु, अयमेव उपदेशः अस्ति। तो काव्य उपदेश भी करता है आपको। कथम उपदिशति काव्यम, कथम उपदेशस्य योजनम करोति। तो देखिए, उपदेश का जो उपदेश देने का जो तरीका है ना, 3 प्रकार का माना है आचार्य मम्मट ने। उपदेशः त्रिधा उपदीयते, त्रिधा दीयते। अस्तु केन कस्मैचित्। कथम? यथा राजा उपदिशति, है ना। युष्माकं ये परमाध्यक्षाः सन्ति, अथवा युष्माकं गुरुकुलस्य ये व्यवस्थायां प्रमुखाः सन्ति आचार्याः, तेषामपि उपदेशः राजा एव, अस्तु राज्ञ एव। तो एकः अयम् उपदेशः, अस्तु यथा राजा उपदिशति। तो राज्ञः वचनेषु तन्द्रादिकं न भवति। पुनः तत्र यथा उक्तं तथा ग्रहीतव्यं भवति वचः। देखा है गवर्नमेंट के ऑर्डर जो होते हैं कि मतलब उसमें ऑर्डर निकाला गवर्नमेंट ने कि कोविड के समय में आपको मास्क लगा करके रखना है, ऐसा आदेश सामान्य जन के लिए दिया जाता है। अब आपने अपनी सुविधा के अनुसार निकाल लिया कि नहीं नहीं, जब तक गुरुकुल के अंदर रहेंगे तब तक तो कोई नहीं लगाना मास्क वास्क, बाहर जाएंगे तो सरकार की बात मानेंगे। जैसे हेलमेट लगाते हैं ना बाइक पे, इधर तो लगाते भी नहीं लोग, गुजरात में इतना हमने नहीं देखा। तो अब उसको अपने हिसाब से आप कई बार मान लेते हैं। तो अपने हिसाब से जब मान लेते हैं तो क्या होता है, दंड मिलता है उसका, अगर आप नियम का उल्लंघन करते हुए पाए जाते हैं। तो राजा का उपदेश कैसा होता है? शब्दशः गृहीतव्यो भवति। अस्तु, द्वितीयः उपदेशः भवति मित्रोपदेशः। यथा भवत्सु एकः अपरम् उपदिशति, अयि भो भवान् एतत् कार्यं ह्यः अकरोत्, एतत् कार्यं न समीचीनम्, अतः एतदस्माभिः न कर्तव्यम्, है ना। भवान् मन्मित्रमस्ति इति कृत्वा तुभ्यम् इदं वदामि तव हिताय। तो ये हो गया मित्र का उपदेश। मित्र के उपदेश में जो है वो अर्थ प्रधान होता है, ठीक है। उसमें ऐसा नहीं है कि राजा की तरह आपको शब्द से उसको स्वीकार करना है। राजा का तो रिटर्न ऑर्डर होता है ना। यथा गुरुकुले किमपि विधेयम् अस्ति छात्राणां, तर्हि तत्र गुरवः विलिख्य क्वचित् भित्तौ स्थापयन्ति। सर्वे छात्राः, यद्यपि सन्ध्याकालः प्रातः 5:30 अस्ति, परन्तु श्वः कश्चित् कार्यक्रमः अस्ति, तदाग्रहात् श्वः सर्वे छात्राः किंचित शीघ्रम् उत्थाय 4:30 संध्यावंदनं विधास्यन्ति। तो अयम आदेशः शब्दशः पालनीयः, न तथा मित्रादेशः। होता है कि नहीं? गुरुजी ने बुलाया है तो 4:30 पे ही पहुंचना है, मित्र बुलाता है तो पहुंचते हो नहीं, 4:30 का 4:45, 5 भी बजता है। तो मित्रोपदेशे अर्थस्य प्रधानता भवति, राज्ञः उपदेशे गुरोः उपदेशे शब्दस्य प्रधानता भवति। अगर गुरुजी ने कहा है 4:30, तो 4:30 तक पहुंचना है, 4:31 पे फिर दंड मिलेगा। अस्तु, अयमस्ति द्विविधः उपदेशः। एकः उपदेशः भवति
कान्तायाः उपदेशः, पत्नी भी उपदेश करती है ना। एतावता भवतां कदाचित् न स्यात्, परन्तु यदा भविष्यति तदा भवन्तः ज्ञास्यन्ति। अयमपि कश्चन उपदेशः भवति, पत्न्याः उपदेशः। तत्र किं भवति, कदाचित् जनः राज्ञः उपदेशे मतिं न कुर्यात्, अथवा कदाचित् मित्रस्यापि उपदेशे मतिं न कुर्यात्, परन्तु यदा काचित् रमणी तस्य प्रेयसी तम् उपदिशति, अयि भो त्वया एतन्न कर्तव्यम् एतत् कर्तव्यं, तदा झटिति स्वीकरोति। अयि भोः एतदेव कार्यं यदा गुरुः वदति स्म तदा भवान् 10 वर्षेष्वपि एतत् वचनं न पालितवान्, मित्राणि बहुधा अकथयन् भवान् एतत् करोतु, तदापि न करोत् भवान्, इदानीं पत्न्या सकृदुक्तो भवान् तथा कर्तुं प्राभवत्। तो अयमस्ति उपदेशस्य विशेषः। गुरुजी जब बोलते थे तो उनकी बातें थोड़ी कठिन होती थी, उनसे कुछ कम कठिन होती थी मित्र की बातें। गुरुजी की अपेक्षा मित्र की बात जल्दी सुन लेता है व्यक्ति, है ना। और उस मित्र की भी अपेक्षा कांता की जो बात होती है, रमणी की जो बात होती है, उसको अधिक मानता है। इदानीम अयं प्रश्नः अस्ति, इदं काव्यं किमिव उपदिशति, ये जो काव्य है वो इन तीनों में से किसके समान उपदेश करता है। तो बोले भैया देखो, काव्य जो है ना वो अगर राजा के समान उपदेश करेगा तो कोई नहीं सुनेगा उसकी बात, होता है कि नहीं। सरकार ने कितने नियम निकाल रखे हैं, आप लोग मानते हो? कोई नहीं मानते, हम ही नहीं मानते कभी बार। तो हेलमेट लगा के चलना है, हाँ, इंडिकेटर देना है, तो क्या क्या करना है, केवल आपको दाईं ओर से ही किसी वाहन को ओवरटेक करना है, बाईं ओर से नहीं, कितने नियम है सरकार के, कौन मानता है। हाँ, कश्चित् एकाकी एव विरलः जनः तादृशः भवेत् यः सर्वान् सर्वकारीयान् नियमान् मनुते। हाँ, अन्यथा सर्वेपि अस्मादृशाः। तो तदपेक्षया मित्राणाम् उपदेशम अधिकम मन्वते जनाः, है ना। उसकी अपेक्षा जो मित्र बोलते हैं, आपस के संबंधी जो बात बोलते हैं, उसको अधिक लोग मानते हैं। और उसकी भी अपेक्षा मित्रों की भी जो बात नहीं सुनता, वो किसकी बात सुनता है, तो प्रेयस्याः, प्रेयसी की बात वो मानता है। अस्तु, अतः काव्यम प्रेयसी इव उपदिशति। काव्य कैसे उपदेश करता है, कांता के समान। भैया कांता के उपदेश में ऐसा क्या वैलक्षण्य है, ये न काव्यम कांता इव उपदिशति, न मित्रमिव, न राजा इव, अपितु कांता इव कांता सम्मितम उपदिशति। तावत् वैलक्षण्यम किमस्ति। हाँ, कांता किम करोति, साक्षात् न उपदिशति। हाँ, यदि कश्चित् मदिरां पिबति जनः, तस्य गुरुः तं जानाति वृत्तान्तं, गुरुः तं भृशं शब्दवाणैः ताडयति, उपदिशति च। हाँ, मरिष्यति भवान्, एतद् भविष्यति, नरके पतिष्यति, हाँ, मदिरां पिबति ब्राह्मणो भूत्वा, हाँ, त्वं तु कलङ्कः अस्ति ब्राह्मणकुले, एवं बहु किमपि, परन्तु सः मदिरापानं न त्यजति जनः। तथैव मित्राण्यपि कथयन्ति के दन एतत् समीचीनं नास्ति भोः, मदिरापानं न कर्तव्यं त्वया। पश्यन्तु, तदस्माकं मित्रमासीत् खलु, तस्य नगरस्य, हाँ हाँ, स गतः दिवं स्वर्गं प्राप्तः, केन, अनेन मदिरापानेनैव, अतः त्वमपि मा पिब। अस्तु, एवं मित्रम् उपदिशति। तदा 20 जनेषु 5 जनाः मदिरापानं त्यजन्ति। हाँ, परन्तु पत्नी यदा आगच्छति तदा सा जानाति यत् अयं मदिरां पिबति। अस्तु, तर्हि सा प्रथमदिने आगत्य तं नायकं मदिरापानात् निवर्तयितुं न उपक्रमते। आदौ स्वकटाक्षादिभिः
अस्तु, स्वलावण्य राशिना तम वशीकरोति, क्योंकि जब तक अपने वश में नहीं करेगी अपने गुणों से, अपने स्वरूप से इस नायक को, तब तक इसकी बात सुनने वाला वो नहीं है। तो आदौ स्व कटाक्षादिभिः नायकं वशीकरोति, तदा वशीकृत्य कदाचित् प्राप्तावसरतया तं कथयति, अयि भोः, एकां वार्तामहं त्वया साकं चिकीर्षामि। सः, अस्तु अस्तु वदतु भोः प्रिये, यदि भवान मयि प्रेम निधत्ते, अगर तुम मुझसे ऐसे ही बोलती है नायिका, अगर तुम मुझसे प्रेम करते हो, हाँ हाँ अवश्यं करोमि एव, तत्र कः संशयः, तर्हि एनां मदिरां त्यज, मदिरापानं त्यज, एतद् मह्यं न रोचते। अयि भो, अस्तु एवमस्ति, तुभ्यं न रोचते, अस्तु, अस्मात् दिनादहं मदिरापानं त्यजामि, यतोहि एतत् मदिरापानं तुभ्यं न रोचते, मम गुरवे न रोचते स्म, मम मित्रेभ्यः न रोचते स्म, तदा अहं त्यक्तुं प्राभवम्, इदानीं तुभ्यं न रोचते, अतः अहम् एतत् त्यजामि। तदा 20 जनेषु प्रायः 16 जनाः 17 जनाः त्यजन्ति, द्वित्राः धूर्तास्तु कदापि न त्यजन्ति, तत्रैव मृताः भवन्ति, तेषां तु अन्या एव वार्ता। परन्तु परन्तु कान्तायाः उपदेशः मित्रोपदेशापेक्षया, राजोपदेशापेक्षया अधिकं प्रभावं करोति, है ना। अतः काव्यम कांता संमितम उपदेशम करोति। अस्तु, काव्य भी क्या करता है, काव्य काव्य का उपदेश क्या होगा, रामादिवत वर्तितव्यम न रावणादिवत। तो क्या आप पढ़ने जाएंगे अभिज्ञान शाकुंतलम, तो वहां पहली पंक्ति यही लिखी है क्या, रामादिवत वर्तितव्यम न रावणादिवत, या आप मान लीजिए रामायण पढ़ने भी जाएंगे तो वहां पर पहली पंक्ति यही लिखी है क्या, रामादिवत प्रवर्तितव्यम न रावणादिवत, ये तो नहीं है। वहां पर अच्छे अच्छे ललित पदावलियां हैं, अच्छे अच्छे दृश्य मिलेंगे आपको। हाँ, दुष्यंत सब हिरण का पीछा कर रहा है, फिर कण्व के आश्रम में जाता है, शकुंतला को देखता है, उस पर मुग्ध होता है, ऐसे ऐसे आपको जीवंत चित्रों के द्वारा कवि उपदेश करता है अंतिम में जाकर के, कि स्त्रियों के लिए तो ये उपदेश है कि कदापि एकांतवास किसी पुरुष के साथ नहीं करना चाहिए, है ना। पुरुषों के लिए भी आगे उपदेश करता है। तो काव्यम कथम उपदेशति, यथा कांता स्वकटाक्षादिभिः नायकं वशीकृत्य कर्तव्ये प्रवर्तयति, अकर्तव्यान् निवर्तयति, तथैव काव्यमपि स्वललित पदावली चारुचित्रैः सहृदयम् उपदिशति, यत् रामादिवत् वर्तितव्यं न रावणादिवत्। अस्तु, तो कांता सम्मिततया उपदेश युजे, इदानीं तत्र समासं पश्यन्तु, उपदेशस्य युक् उपदेशयुक् तस्यै उपदेश युजे। अस्तु, कान्तायाः सम्मितं कान्ता सम्मितं, कान्ता सम्मिततस्य भावः, कान्ता सम्मितस्य भावः कान्ता सम्मितता, भाव में तल प्रत्यय करेंगे और फिर उससे तृतीया करेंगे, तो कान्ता सम्मिततयोपदेश युजे इति तृतीयान्तमेकं पदं भवति, तस्य तृतीयान्तस्य पदस्य अग्रिम पदेन सह सन्धिकार्यं भूत्वा इत्येकं पदं प्रतीयते, परन्तु अत्र पदद्वयमस्ति। अस्तु, एतत् मनसि कुर्वन्तु। अत्र कस् सन्धिरस्ति, कान्ता सम्मिततयोपदेश युजे इत्यत्र कस् सन्धिः, गुणसन्धिः। अस्तु, इदानीं ममटाचार्यः पृच्छते, आपने बोल तो दिया कि काव्य से यश होता है, काव्य से पैसा मिलता है, काव्य से व्यवहार का ज्ञान होता है, काव्य से अमंगलों का नाश होता है, काव्य से आनंद होता है, काव्य उपदेश देता है नायिका के समान। इदानीं प्रमाणम अपेक्षते भोः, नहीं प्रतिज्ञा मात्रेण अर्थ सिद्धि ही। हाँ, केवल कहने मात्र से अर्थ सिद्धि नहीं होती, प्रतिज्ञा कर लेने मात्र से। अब प्रमाण दीजिए किसको यश मिला,
किसको धन मिला काव्य करने से, हाँ, किसके अमंगल का नाश हुआ। तर्हि तत्र प्रत्येकं काव्य प्रयोजनस्य सार्थक्यं प्रतिपिपादयिषुः ममटाचार्यः वृत्तिशास्त्रं करोति। इदानीं पश्यामः कस्य धनं काव्येन जातं, कस्य यशः काव्येन जातम् इत्यादि अस्तु। पश्यन्तु, कालिदासादीनामिव यशः काव्यं किं करोति, तो कालिदासादीनामिव यशः करोति। यशः इति द्वितीयान्तं पदमस्ति, यतोहि अग्रे अत्र अस्मिन् वाक्ये करोति इति क्रियापदम् आयास्यति अस्तु। तर्हि काव्यम् इति कर्तृपदमस्ति, तत् कुत आनेयं, कारिकातः आनेयं। यहाँ पर जो काव्यम ये पद है ना, कारिका से ही लेना है। आगे जाकर के वैसे काव्यम पद मिलेगा आपको स्वतंत्र स्वतंत्र भी, लेकिन अभी आप यही समझिए, ठीक है। तो यहाँ पर वाक्य जो बनेंगे वो कर्तृवाच्य के वाक्य बनेंगे, ठीक है। भाववाच्य के वाक्य या कर्मवाच्य के भाव नहीं, वाक्य नहीं बनेंगे, ठीक है। तो देखिए, करोति क्रिया है, काव्यम करता है, बस अब कर्म ही चाहिए हमको। तो काव्यम यशः करोति, यहां पर विशिष्ट क्रिया है, अस्ति भवती का अध्याहार नहीं करना है, ठीक है। तो वो कहाँ है, आगे आएगी वाक्य में, ठीक है। तो कालिदासादीनामिव यशः करोति, किम करोति, काव्यम करोति, यशः करोति। तो बोले यशः कस्य यशस् यशश्चकार काव्यम, काव्य ने किसका यश किया, तो बोले कालिदास का यश किया, है ना। कालिदासः कियान् प्रसिद्धो कविः, प्रसिद्ध कविः, है ना। वयम् इदानीं 2000 वर्षेभ्यः परमपि कालिदासं तथा स्मरामः यत् कालिदासः अस्माकं प्रत्यक्ष विषयः आसीत्, अस्ति न वा एतत्। भवत्सु अस्मासु, भवत्सु न अस्मासु, भवन्तः तादृशाः कदाचित् वयं स्मः ये स्वपितामहं न स्मरन्ति एतावता, यतोहि तेषां जन्मनः प्रागेव पितामहस्य तत्र स्वर्गगतिर्जाता। तो अस्मासु बहवः तादृशाः कदाचित् स्म ये खलु स्वपितामहं न परिचिन्वन्ति, परन्तु यः खलु पितामहः 50 वर्षेभ्यः पूर्वम् आसीत् अथवा 30 वर्षेभ्यः पूर्वम् आसीत्, परन्तु 2000 वर्ष पूर्वं जायमानं कालिदासं वयं तथा स्मरामः यत् कालिदासः अस्माकं मित्रमस्ति अथवा अस्माकं सम्बन्धी अस्ति, अस्ति न वा तथा वार्ता। तर्हि अत्र कारणं किमस्ति, कालिदासस्य यशः अस्ति। कालिदासस्य कविताजन्यं यत् यशः अस्ति, तद् यशः एव कालिदासं स्मारयति, चिरस्थायी भूत्वा कालिदासस्य यशः कालिदासं स्मारयति, है ना। अर्थात कालिदासः भौतिक देहं त्यक्त्वा दिवंगतः, परन्तु यशः कायेन जीवति। अस्तु, कालिदासस्य यशः इदानीम् अस्ति, अस्तु। तो कालिदासादीनामिव यशः करोति काव्यम्, अस्तु। इदानीं धनं कस्य जातं, तदा उच्यते श्रीहर्षादिर्धावकादीनम् इव धनं करोति किम काव्यम। काव्य जो है वो धन भी करता है, धन का भी लाभ होता है, अस्तु। इयं काचित् किंवदन्ती कथा अस्ति। सा इत्थमस्ति यत् श्रीहर्ष नामा एकः राजा भारते बभूव। तस्य राज्ये एकः रससिद्धः कविः, धावकः कविः अपि बभूव, परन्तु धावकः कविः अतीव दरिद्रः आसीत्। अतः धावकस्य गृहे कविताः बहव्यः विलसन्ति स्म, परन्तु भोक्तुं भोज्यं किमपि नासीत्। तर्हि तदस्ति खलु, बुभुक्षितैर्व्याकरणं न भुज्यते, है न। पिपासितैर्काव्यरसो न पीयते, कियानपि रससिद्धो कविर्भवान्, परन्तु
क्षुन्निवृत्तिं कर्तुं तत् भवदीयं काव्यं न सेत्स्यति, है ना। अतः धावकः कविः स्वीयाम् एकां रचनां, तत्र समीक्षकाः इत्थं कथयन्ति यत् या इदानीं रत्नावली नाटिका अस्ति खलु, एका प्रसिद्धा नाटिका अस्ति रत्नावली, तत्र उदयनस्य वृत्तान्तः अस्ति सागरिकया सह, प्रेमवृत्तान्तः। सा एव रचना तेन विक्रीता। कस्मै? श्रीहर्षाय, हर्षदेवाय। नाम सः धावकः कविः हर्षदेवाय स्वीयाम् एकां रचनां न्यवेदयत्। ततश्च श्रीहर्षः प्रसन्नः भूत्वा तस्मै धावकाय महद्धनम् अयच्छत् इति एका कथा अस्ति। तर्हि तत्र भवन्तः भूयांसः जनाः आक्षेपन्ति, अयि भोः इदं तु न नैतिकं कार्यं यत् कश्चित् स्वीयां कवितां विक्रीणाति, न बेचता है। परन्तु तथा विक्रयणमिदं नास्ति। कविः एकां कवितां न्यवेदयति, सः याचनां न करोति, याच्यां न करोति, यदहं तुभ्यम् इदानीं यथा जनाः कुर्वन्ति कि अहम् अष्टलक्षात्मकं धनं स्वीकरिष्यामि एकस्यां रात्रौ कवितां पठितुं, तथा नास्ति। अत्र आग्रहः नास्ति। एकः कविः यथेष्टम् एकां स्वीयां रचनां राज्ञे निवेदयत्, राजा च प्रसन्नीभूय तस्मै किञ्चित् धनम् अयच्छत् इति मिथः। तत्र आग्रहः कुत्रापि नास्ति। तो एवं धावकस्य धनम् अजायत। कस्माद् अजायत? काव्याद् अजायत। अतः काव्यात् धनं भवति इत्यपि एकं प्रयोजनं काव्यस्य अस्ति। अतः काव्यं धनं करोति। कस्य इव? तो श्रीहर्षादेः यथा धावककवेः धनं समजनि, तथा यः काव्यं करोति तस्य धनं भवति। अस्तु, पुनः उच्यते शिवेतरक्षतये अमङ्गलानां नाशोऽपि काव्यात् भवति। तत्र किं प्रमाणम्? तत्र उच्यते आदौ व्यवहारविदे, व्यवहारस्य ज्ञानं काव्यात् भवति। तत्र किं प्रमाणम्? तत्र एवमस्ति। अत्र पाठे भवतां गुरवः सन्ति, भवतां मित्राणि सन्ति, स्वामिपादाः सन्ति, अन्येपि मान्याः कदाचित् स्युः। तत्र भवतां व्यवहारः अत्र उपस्थितेषु जनेषु समानः न भवितुम् अर्हति। यथा भवान् स्वमित्रेण व्यवहरति तथा गुरुभिः सह, आचार्यैः सह, स्वामिपादैः सह न व्यवहरति। यथा भवान् स्वमात्रा सह व्यवहरति तथा अत्र मित्रेण सह न व्यवहरति। अर्थात् प्रत्येकं जने अस्माकं व्यवहारः भिन्नो भवति। अस्तु, एवं व्यवहारस्य ज्ञानमस्माकम् अतीव आवश्यकं, यत् केन जनेन सह अस्माकं कथमो व्यवहारः भवेत्। व्यवहार ज्ञानं विना अस्माकं अपयशो महत् प्रसरति। अस्तु, क्या बोलते हैं कि देखो कितना बड़ा व्यक्ति हो गया है, लेकिन इसको व्यवहार का ज्ञान नहीं है। तो व्यवहार का ज्ञान कैसे होगा? तो वही बता रहे हैं, राजादिगतः उचिताचार परिज्ञानम्। आदिशब्देन ये केऽपि पूज्याः सन्ति, तेषु उचिताचारस्य परिज्ञानम् किं करोति? काव्यं करोति। यथा कश्चित् यतिः यदा आगच्छति, अथवा यः कोऽपि अतिथिः यदा आगच्छति, अथवा अस्माकं गृहात् गच्छति, तदा उत्थाय वयं तस्य मानं कुर्मः, उत्थाय वयं तस्य अर्चां कुर्मः इति कः उपदिशति? पश्यन्तु, शिशुपालवधे प्रथमसर्गे यदा नारदो मुनिः स्वर्गात् भगवन्तं कृष्णम् आजगाम। अस्तु, इयं प्रथमसर्गस्य कथा अस्ति।
तदा भगवान् यदुपतिः स्वसिंहासनादुत्थाय अभिवादयति स्वर्गादुपस्थितं देवर्षिणं देव अस्तु नारदं। पुनः यदा नारदो मुनिः इंद्र संदेशं भगवते निवेदयित्वा गच्छति तदा भगवान् उत्थाय पुनः नारदम् अभिवादयति। तो एतद् शिशुपालवधं यदा वयं पठामः तदा अस्माकं ज्ञानं भवति यत् कथम् अतिथिजनो अस्माभिः समादरणीयः। अस्तु, हाँ। इदमस्ति व्यवहारज्ञानम्। अभिषेक एतत् जी, किमिति? अस्माकं पाठ्यक्रमे अपि शिशुपालवधस्य प्रथमः सर्गः। आहा, महान् मोदः। तर्हि अवश्यं भवन्तः तेन हाँ। तेन व्यवहारविशेषेण विज्ञाः स्युः। अस्तु, तो एवं पश्यन्तु कथं तत्र भगवान् स्वयं यः सर्वलोकस्वामी अस्ति तादृशः श्रीकृष्णः व्यवहारं वेदयति युष्मान् अस्मान् सर्वान्। हा? तो एवं व्यवहारस्य ज्ञानं केन भवति? काव्येन भवति। अतः काव्यं व्यवहारं करोति। व्यवहारं नाम व्यवहारज्ञानं करोति, उचिताचारपरिज्ञानं करोति। हा, अस्मिन् जने अयम् उचिताचारः, अस्मिन् जने अयम् उचिताचारः। एवमपि नास्ति यत् कश्चित् तुच्छः जनः तस्मिन् जने वयं अतीव प्रकृष्टम् आचारं तस्मै दर्शयामः। एवमपि अनुचितं। यः जनः यादृशम् आचारम् अपेक्षते, यादृशं व्यवहारम् अपेक्षते, तादृशं तदनुगुणं व्यवहारं तत्र वयं एवं नास्ति यद् वयं तु संस्कृतछात्राः स्मः, वयं कुत्रापि तत्र यदि कश्चित् दुर्जनः अस्ति चेत् तत्र तेन सह अपि वयं सज्जनस्य इव व्यवहारं कुर्मः इति नास्ति। यः दुर्जनः तत्र दुर्जन इव व्यवहारः, यः सज्जनः तत्र सज्जन इव व्यवहारः, यः गुरुः तत्र गुरोः व्यवहारः। तो यस्य कस्यापि जनस्य एकः उचिताचारः भवति, तादृशम् उचिताचारं कः वेदयति? काव्यं वेदयति। अस्तु, तो एतदस्ति व्यवहारस्य ज्ञानं कथं भवति। ततः आदित्यादेर्मयूरादीनामिव अनर्थनिवारणम्। एतदपि प्रतिजानीते खलु मम्मटाचार्यः यत् काव्यम् अमङ्गलं नाशयति। तत्र अमङ्गलनाशः काव्यात् कथं भवति इत्यत्र प्रमाणं किञ्चित् उपन्यस्यति। पश्यन्तु, एकः अत्रापि काचित् कथा अस्ति। वस्तुतः किम् अस्ति, कथां श्रुत्वैव अयं प्रमेयविशेषः अस्माभिः अवगन्तुं शक्यते, अन्यथा तत्र अवगतिरेव न भवति। तो वस्तुतः आदित्यनामा एकः कविर्बभूव, न मयूरनामा कश्चित् कविर्बभूव, यः शापवशात् कुष्ठरोगं प्राप्तवान्। तत्र इत्थं कथा अस्ति यत् अयं बाणभट्टस्य कवेः श्यालकः आसीत्, है न, पत्न्याः भ्राता। तो कदाचित् बाणभट्टः तस्य स्वपत्न्या सह रमणवार्तायाम् आसीत्। तस्य बाणभट्टस्य पत्नी कृतमाना आसीत्, मानिता आसीत्। अतः बाणभट्टः तां प्रसादयति स्म। अयमपि प्रातः काले तत्र बाणगृहं प्रापत्। तदा स्वभगिन्याः कृते अनेन मयूरकविना किञ्चित् तथा उक्तं यत् वाक्यं कश्चित् भ्राता स्वभगिन्यै न वक्तुं शक्नोति। अर्थात् तत्र मर्यादाभङ्गो भवति। अस्तु, तादृशं शृङ्गारभूयिष्ठं वचनम् अनेन मयूरेण स्वभगिन्यै उक्तं। तदा स्वभ्रातुः मुखात् तादृशं शृङ्गारबहुलं वाक्यं श्रुत्वा स्वविषयकं सा अस्मै क्रुद्धा, अस्य भगिनी मयूरस्य। तदा
सा अस्मै शापमदात् यत् त्वं कुष्ठरोगं अ, प्रा प्राप इत्यादिकं किञ्चित्। तो तेन शापेन अयं कुष्ठरोगं प्रापत्। तस्य कुष्ठरोगस्य पीडया पीडितः सन् अयं हरिद्वारनगरं गत्वा भगवतः सूर्यस्य एकं स्तोत्रकाव्यम् अलिखत्, यत् कृपावशात् भगवान् सूर्यः तत्र आगत्य अस्य कुष्ठरोगपीडां न्यवारयत् इति काचित् अस्ति कथा। तो काव्यात् अमङ्गलनाशः भवति। हाँ? यथा सूर्यशतकम् इति तस्य काव्यस्य नाम अस्ति। तत्र भगवतः सूर्यसम्बद्धानि शतं पद्यानि सन्ति। अस्तु, सूर्यशतकं तु तस्य मयूरकवेः अमङ्गलनाशः काव्येन यथा अजायत तथा काव्यम् अमङ्गलनाशम् अपि करोति। अस्तु, अनर्थस्य निवारणम् अपि करोति। एतत्तु कवेः वयं जानीमः। यदा वयं भक्तिप्रधानं काव्यम् आस्वादयामः, यथा वाल्मीकिरामायणं, यथा श्रीमद्भागवतम्, एतानि सर्वाणि काव्यान्येव। तत्र एतेषां काव्यानां विषयः भगवान् अस्ति इति कृत्वा अस्माकं कदाचित् लोकानां भ्रमः अयं स्यात् यत् इदं तु अन्यत् किमपि, परन्तु इदं सर्वमपि काव्यजातमेव। एते सर्वेपि कवय एव, मुनयः अपि कवयोऽपि। एवम् एतादृशानां रामायणसदृशानां काव्यानां, भक्तिबहुलानां काव्यानाम् आस्वादनात् अस्माकं पाठकानामपि अमङ्गलानि नष्टानि भवन्ति। तु काव्यं पाठकानां कर्तॄणां च उभयेषाम् अमङ्गलं, अनर्थस्य निवारणं करोति, अमङ्गलं नाशयति। अस्तु, द्वितीयं सकल प्रयोजनमौलिभूतम्। यावन्ति प्रयोजनानि सन्ति काव्यस्य, कियन्ति प्रयोजनानि सन्ति? तत्र 6 प्रयोजनानि सन्ति। तेषु मौलिभूतं प्रयोजनं किमस्ति? तत्र एवमस्ति, यत् मुख्यं तत्त्वं भवति तत् मौलौ तिष्ठति, शिखरे तिष्ठति। अस्तु, अतः काव्यप्रयोजनेष्वपि यत् मुख्यमस्ति प्रयोजनं तदस्ति मौलिभूतं प्रयोजनम्। अस्तु, तत् किमस्ति? तत्र उच्यते सकलप्रयोजनमौलिभूतम्। एतत् सर्वमपि आनन्दम् इत्यस्य विशेषणमस्ति। अस्तु, द्वितीयायाः एकवचनस्य इति रूपमस्ति आनन्दम्, यतोहि इदं वाक्यं कर्तृवाच्यस्य अस्ति। अतः अस्य विशेषणान्यपि सर्वाणि द्वितीयायाः एकवचने एव स्युः। तो सकलप्रयोजनमौलिभूतम् आनन्दम्। कीदृशम् आनन्दम् अस्ति? आनन्दः अस्ति सकलप्रयोजनमौलिभूतः। काव्यस्य यावन्ति प्रयोजनानि सन्ति अर्थप्राप्त्यादिः, तेषु हाँ, रिकॉर्डिंग 1 कलाक 5 मिनट में 30 सेकंड चालू है ना? रिकॉर्ड चालू है। ऐसे क्या नहीं?